श्रीविघ्नेश्वराष्टोत्तरशतनामस्तोत्रम् विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः सर्वतनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदी चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः सर्वतनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदी चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः
स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदी चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रह ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणीर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः
अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदी चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुत्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदी चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुत्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो
गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशः सिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो
वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवेतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो
वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनो सुखमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययो पूतो
दक्षोऽध्यक्षो द्विजप्रियः अग्निगर्भच्छिदिन्द्रश्री प्रदो वाणी बलप्रदः सर्वसिद्धिप्रदः शर्व तनयः शर्वरीप्रियः सर्वात्मकः सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरः शक्तिसंयुतः लम्बोदरः शूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालोग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धः सिद्धार्चितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतः कृतिः द्विजप्रियो वीतभयो गदे चक्रिक्षुचापधृत् श्रीदोजोत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेता जटिलः कलिकल्मषनाशनः चन्द्रचूडामणिः कान्तः पापहारी समाहितः आश्रितश्रीकरः सौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्मद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठ ओ विभुदेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतकः स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डोऽग्रणिर्धीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रह समस्तजगदाधारो मायी मूषकवाहनः हृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नाम्नां विघ्नेश्वरं विभुं तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकं दूर्वादलैर्बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् वाप्नोति सर्वविघ्नः प्रमुच्यते। श्रीविघ्नेश्वराष्टोत्तरशतनामस्तोत्रम् श्रीविघ्नेश्वरार्पणमस्तु। ॐ श्रीविघ्नेश्वराय नमः।